श्रीमात्रे नमः श्रीगुरुभ्यो नमः चतुष्षष्ट्या तन्त्रै सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्तवन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरधरविशीतकिरणः स्मरो हंस तदनु च परामारहरयः ृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधिमहाभोगरसिकाः भजम्ति त्वम् चिंता मणि गुणनिबद्धाक्षवलयः सिवाग्नोजुहम् तस्सुराभिग्रुता शरीरं से त्वं सिंबो सिसिमिहिरावक्षो से रुहायुगम् कावत्मानम् मन्ये नवात्मा ेषी व्ययमुभय साधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः मनस्त्वं व्योम त्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वम् त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन विवृषे तवाग्नाचक्रस्तं तपनसि सिकोटिद्युतिधरम् పరం వందే ందే పరిమిళం పరచిద యమాధ్యన్ భక్త రవి శిశుచీ నా విషయే నిరాలోకేకే నివసతి భాకువనే विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्यासि किरणसारूप्यसरणिं विधूतां तर्द्वान्ता विलसति च कोरीव जगति समुन्मीलत्संवित्कमलमकरं दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महता मानसचरम् यदापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राय दृष्टिशिशिरमुपचारं रचयति कटित्वतं शक्त्या तिमिरपरिबन्धिस्फुरणया स्फुरन्नानरत्नाभरणपरिणधेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्